श्रूयते मम ध्वनिः? भवत् भवत्यः मम शब्दं श्रोतुं शक्नुवन्ति वा? आं आं महोदय। महोदय। अस्तु। गतकक्षायां वयं किं पठितवन्तः? सः एषः, सा एषा, तत् एतत्। भवत्यः सर्वे स्मरन्ति वा? आं महोदय। हम्म, अस्तु। अद्य वयं वाक्यव्यवहारपुस्तकस्य स्तवकस्य तृतीयपाठं पठिष्यामः। वयं प्रथमपाठं द्वितीयपाठं प्रथमकक्षायां प्रथमपाठं द्वितीयपाठं च वयं पठितवन्तः। अद्य वयं प्रथमस्तवकस्य तृतीयपाठं पठिष्यामः। अहं स्क्रीन् शेर् करोमि, भवन्तः द्रष्टुं शक्नुवन्ति न वा सूचयन्तु। अस्तु, किञ्चित् निमिषं यावत् प्रतीक्षां कुर्मः। भवन्तः द्रष्टुं शक्नुवन्ति वा? आप सभी देख पा रहे हैं? आं आप सभी को आं दिखाई महोदय। दे रहा है? आं महोदय। अस्तु, पश्यतु। प्रथमस्तवकः तृतीयपाठः। प्रथमस्तवकः तृतीयपाठः दृश्यते वा? आम् हम्म। प्रथमस्तवकः तृतीयपाठः वयं पठामः। पश्यन्तु, अत्र युवकः अस्ति। युवकः, युवकौ, युवकाः। युवकाः। सैनिकः अस्ति। सैनिकः, सैनिकौ, सैनिकाः। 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 हम्म। अनन्तरं पश्यन्तु, वृक्षः अस्ति। वृक्षः, वृक्षौ वृक्षौ। वृक्षौ, वृक्षाः। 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 तर्हि वृक्षः, वृक्षौ, वृक्षाः। वृक्षाः। इदानीं वयम् अभ्यासं कुर्मः। आरक्षकः, आरक्षकौ, आरक्षकौ आरक्षकाः। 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 इदानीं अर्चकः। अञ्जलि वदतु, अर्चकः। अर्चकः अर्चकौ अर्चकाः। अर्चकः, अर्चकौ, अर्चकाः। उत्तमम्। अनन्तरम् आस्था, छात्रः। छात्रः, छात्रौ, छात्राः। बहु सुन्दरम्। सृष्टि, मार्गः। सृष्टिमार्गः। मार्गौ, मार्गाः। मार्गः, मार्गौ, मार्गाः। मार्गाः। अंकिता, आसन्दः। आसन्दः आसन्दौ आसन्दाः। उत्तमं। ग्रामः। सर्वे वदन्तु, ग्रामः। मः, ग्रामौ, ग्रामौ ग्रामः, ग्राम ग्रामः, ग्रामौ, ग्रामः। मौ, उत्तमम्। ग्रामाः। उत्तमम्। ग्रामाः। अनन्तरं पठामः। पश्यन्तु, का अस्ति? शिक्षिका अध्यापिका। शिक्षिका शिक्षिके। अस्ति। महोदय शिक्षिका, न दृष्टवती। शिक्षिके, शिक्षिकाः। शिक्षिकाः। शिक्षिका। किं भवत्यः द्रष्टुं न शक्नुवन्ति वा? न महोदय। अन्ये? और सभी को नहीं दिखाई दे रहा है क्या? नहीं महोदय, दिखाई दे रहा दिखाई दे है। रहा। सृष्टि, देखो थोड़ा सा। फिर से लेफ्ट होकर नेट। ज्वाइन करो। हाँ, नेट का इशू रहेगा शायद। हाँ महोदय। हम्म, अस्तु।
शिक्षिका शिक्षिके शिक्षिकाः शिक्षिकाः अनन्तरं माला माले माले मालाः मालाः अस्तु माला माले मालाः अनन्तरं वयम् अभ्यासं कुर्मः वैद्या वैद्ये वैद्याः अनन्तरं माताजी भवती वदतु आरक्षिका माताजी अस्ति माताजी नास्ति प्रीतिजी सॉरी पर मुझे नहीं दिख रहा कौन सा करना है। अस्तु अस्तु चिन्ता नास्ति आरक्षिका तर्हि आस्था वदतु आरक्षिका आरक्षिका आरक्षिते आरक्षिकाः उत्तमम् अंजलि महिला महिला महिले महिलाः सुन्दरम् अनन्तरं सृष्टि स्थालिका स्थालिका स्थालिके स्थालिकाः अनन्तरं पेटिका अंकिता पेटिका पेटिके पेटिकाः अनन्तरं सर्वाः वदन्तु शाटिका शाटिके शाटिकाः शाटिका शाटिके शाटिकाः अस्तु अनन्तरं वयं पश्यामः किमस्ति जननी जनन्यो जनन्याः जननी जनन्यौ जनन्यः जनन्यौ जनन्यः किमस्ति लेखनी लेखन्यो लेखन्यः लेखनी लेखन्यौ लेखन्यः अनन्तरं अंकनी अंकन्यौ अंकन्यः घटी घट्यो घट्यः घट्यौ घट्यः नदी नद्यो नद्यः नगरी नगर्यो नगर्यः नगर्यः कर्तरी कर्तर्यो कर्तर्यः बहु सुन्दरम् अनन्तरं पश्यतु किमस्ति पुष्पं पुष्पम् उत्तमं पुष्पं पुष्पे पुष्पाणि पुष्पं पुष्पे पुष्पाणि फलं फले फलानि यानं यानानि मन्दिरं मन्दिरे मन्दिराणि चित्रं चित्रे चित्राणि व्यजनं व्यजनानि उत्तमं सुन्दरम् अनन्तरं पश्यन्तु तर्हि स्पष्टं वा वचनं तर्हि कति वचनानि सन्ति कति वचनानि सन्ति त्रीणि वचनानि एकवचन द्विवचन त्रीणि वचनानि सन्ति एकवचनं द्विवचनं बहुवचनं स्पष्टं वा तर्हि बालकः किं वचनम् एकवचनं बालकौ द्विवचन बालकाः बहुवचनं स्पष्टं वा बालकः बालकौ बालकाः बालिका बालिके बालिकाः जननी जनन्यौ जनन्यः पुष्पं पुष्पे पुष्पाणि स्पष्टं वा इदानीम् अहम् एकैकं पृच्छामि उत्तरं वदतु अहम् एकवचने वदामि भवती भवत्यः द्विवचने बहुवचने वदतु अस्तु सर्वदा म्यूट् अवस्थायां भवतु यदा अहं पृच्छामि तदा अन्म्यूट् कृत्वा वदन्तु अस्तु आरम्भे कः वदति का वदति आरम्भे सृष्टि भवती वदतु वदतु वृक्षः सृष्टि म्यूट् अस्ति वृक्षः वृक्षो वृक्षः उत्तमं लेखकः लेखकः लेखकौ लेखकाः आसन्दः आसन्दः
आसन्दः आसन्दः आसन्दौ आसन्दाः पत्रिका पत्रिका पत्रिके पत्रिकाः माला माला माले मालाः विमानम विमानं विमाने विमानानि विमानम विमाने विमानानि वदतु लेखनी लेखनी लेखन्यो लेखन्यः उत्तम सम्यक् अनन्तरम् आस्था भवती वदतु पुत्रः पुत्रः पुत्रौ पुत्राः सज्जनः सज्जनौ सज्जनाः बहु सुन्दरं वदतु युवती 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 युवत्यो युवत्यः बहु सुन्दरं वदतु नर्तकी नर्तकी नर्तक्यौ नर्तक्यः वदतु सङ्गणकं सङ्गणकं सङ्गणके सङ्गणकानि सङ्गणकं सङ्गणके सङ्गणकानि अस्तु अस्तु सङ्गणकानि अस्तु इदानीं वदतु स्थालिका स्थालिका स्थालिके स्थालिकाः पत्रिका पत्रिका पत्रिके पत्रिकाः सुन्दरम् अनन्तरम् अञ्जलि भवती वदतु पुस्तकं आम् पुस्तकं पुस्तकं पुस्तके पुस्तकाः न पुस्तकं पुस्तके पुस्तकानि अम् ए आनि अस्तु वदतु चित्रं म्यूट् अस्ति चित्रं चित्रे चित्राणि चित्रं चित्रे चित्राणि वदतु यानं यानं याने यानानि अनन्तरं वदतु सैनिकः सैनिकः सैनिकौ सैनिकाः वदतु चमसः चमसः चमसौ चमसाः द्विचक्रिका द्विचक्रिका द्विचक्रिको द्विचक्रिकाः द्विचक्रिका द्विचक्रिके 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 द्विचक्रिकाः अस्तु अस्तु इदानीं वदतु दूरवाणी दूरवाणी दूरवाणे दूरवाणाः न दूरवाणी दूरवाण्यौ दूरवाण्यः अस्तु दूरवाणी दूरवाण्यौ दूरवाण्यः लेखनी लेखनी लेखन्यौ लेखन्यः उत्तमम् अंकिता भवती वदतु जननी जननी जनन्यौ जनन्यः कूपी कूपी कूप्यौ कूप्यः वदतु अध्यापकः अध्यापकः अध्यापकौ अध्यापकाः गायिका गायिका गायिके गायिकाः उत्तमं सुन्दरम् अग्रे वयं पठामः स्पष्टं वा एकवारम् इतोपि स्पष्टं कारयामि भवन्तः भवत्यः पश्यन्तु एकवारम् अहं पीपीटी दर्शयामि भवन्तः द्रष्टुं शक्नुवन्ति पीपीटी आं महोदय पश्यतु यथा
बालकः अनन्तरं किं भवति वदतु। बालकौ बालकौ अनन्तरं बालकाः बालकाः बालकाः। अत्र पश्यन्तु अन्तिमपदं यथा ककारः कः अनन्तरम् अन्तिमं कौ कः कः कौ कौ काः कौकाः काः कः कौ काः काः इति भवति। सत्यं वा? आं महोदय कः कौ काः। काः इदानीं पश्यतु कः इति किमस्ति? अह अह अस्ति। अह औ औ अनन्तरम् आः आह आह। एवं सर्वत्र समानं भवति। बालकः बालकौ बालकाः, लेखकः लेखकौ लेखकाः, शिक्षकः शिक्षकौ शिक्षकाः। अस्तु, अन्तिमम् अह औ आह। अस्तु, इदानीं पश्यतु बालिका बालिका बालिके बालिके बालिकाः बालिके बालिका बालिके अनन्तरं बालिकाः। एकवचनं बालिकाः द्विवचनं बहुवचनं किं सम्यक्? इदानीं पश्यतु अत्र अन्तिमपदं किमस्ति? का के का अस्ति? का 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 के अस्ति? काः का के काः अस्ति। काः का के काः अस्ति। तर्हि अत्र किं किम् अस्ति? स्वराः के स्वराः सन्ति? पश्यन्तु ए आ आह आ ए अनन्तरं किम् अस्ति? ए ए अनन्तरं ए किम् अस्ति? आह आह। सर्वत्र एवं भवति। आ ए आह। आह यथा लेखिका लेखिका लेखिके लेखिकाः, गायिका गायिका गायिके गायिकाः। अस्तु, गायिकाः अनन्तरं पश्यतु यथा लेखनी लेखनी इति चिन्तयतु। लेखनी लेखनी अनन्तरं किं भवति? लेखन्यो लेखन्यौ लेखन्यः लेखन्यौ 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 अनन्तरं लेखन्यः लेखन्यः। लेखन्यः अत्र किं किम् अस्ति वदतु। इ इ यौ यः यौ यः आ, इ यौ यः। यः इ अस्ति अनन्तरं औ अस्ति औ औ, न्यौ किन्तु एकः यकारः आगच्छति। यकारः अनन्तरं औ। सत्यं वा? आम् यकारः औ अनन्तरं किम् आगच्छति? अनन्तरम् आगच्छति यकारः यः अनन्तरम् अह अह। अह इ यौ यः। लेखनी लेखन्यौ लेखन्यः। लेखन्यः अङ्कनी अङ्कन्यौ अङ्कन्यः। अङ्कन्यः जननी जनन्यौ जनन्यो जनन्यः। लेखन्यः स्पष्टं वा? आम् एवमेव रूपं भवति। अस्तु, इदानीं वयं नपुंसकलिङ्गे पश्यामः। नपुंसकलिङ्गे कथं भवति? न यथा फलं फलं फले फले फलानि अनन्तरं फलानि फलं फले फलानि। अत्र कः स्वरः अस्ति? पश्यतु अत्र कः स्वरः अस्ति? न अम् अनन्तरं ए अनन्तरम् आनि। किं सत्यम्? इम् ए आनि। अस्तु, आं महोदय तो एतदेव स्मरणीयम्। इसको आप सभी को स्मरण रखना है। ठीक है, अंतिम में जो है तो हम सभी शब्दों को बोल सकेंगे। इसको याद रखेंगे तो इसको समझेंगे तो अच्छे से
कोई भी शब्द आपके पास दिया जाए तो आप आसानी से उसका एक वचन, द्विवचन और बहुवचन बोल सकते। सही है? ठीक है, अभी हम लोग आगे बढ़ेंगे। अस्तु। महोदय। सह बालकः, सह बालकः, तौ बालकौ, तौ कौ, ते बालक, तौ बालकौ, तौ बालकौ, ते बालकाः, ते के, ते ते बालकाः बालकाः, सह बालकः, तौ बालकौ, ते बालकाः, सह तौ ते, एकवचने, द्विवचने, बहुवचने। इदानीं वयम् अभ्यासं कुर्मः। यथा सः बालकः, तौ बालकौ, ते ते बालकाः, बालकाः, तथैव आस्था सः वैद्यः वदतु। सः वैद्यः तौ वैद्यौ ते वैद्याः बहु सुन्दरम्। अनन्तरं वदतु अञ्जलि, सः आरक्षकः। सः आरक्षकः तौ आरक्षकौ ते आरक्षकाः। सुन्दरम्। अंकिता, सः अर्चकः। सः अर्चकः, तौ अर्चकौ, ते अर्चकाः। सृष्टि, सः छात्रः। सः छात्रः तौ छात्रौ ते छात्राः। बहु सुन्दरम्। अनन्तरं सर्वाः वदन्तु सः शिक्षकः। सः सः शिक्षकः शिक्षकः, तौ ते तौ शिक्षकाः शिक्षकौ ते ते शिक्षकाः, शिक्षकाः। स्पष्टं? सः, तौ, तौ ते। ते, अनन्तरं वयं स्त्रीलिङ्गे पठामः। सा ताः बालिका, सा ते ते बालिके, ता ताः बालिकाः। सा बालिका, ते बालिके, ताः बालिकाः। बालिकाः सा शिक्षिका, ते शिक्षिके, ताः ताः शिक्षिकाः। इदानीं अंकिता वदतु सा वैद्या, सा वैद्या, ते वैद्ये, ताः वैद्याः। सृष्टि, सा आरक्षिका, सा आरक्षिका ते आरक्षिके ताः आरक्षिकाः। अंजलि, सा तंत्रज्ञा, सा तन्त्रज्ञा ते तन्त्रज्ञे ताः तन्त्रज्ञाः। उत्तमम्। आस्था, सा महिला, सा महिला ते महिले ताः महिलाः उत्तमम्। सर्वाः वदन्तु सा पाचिका, सा ते सा पाचिके पाचिका, ताः ते पाचिकाः पाचिके, ताः ताः पाचिकाः। पाचिकाः। उत्तमम्। स्पष्टं वा? सा, ते, ताः। आम् अनन्तरं पठामः सा जननी, ते ते जनन्यौ, ते ताः जनन्यौ जनन्यः, ताः जनन्यः ताः जनन्यः। एवं सा भगिनी, ते भगिन्यौ, भगिन्यौ ताः भगिन्यः। ताः भगिन्यः सृष्टि वदतु सा जननी, सा जननी ते जनन्यौ ताः जनन्याः। उत्तमम्। अंजलि, सा नर्तकी, सा नर्तकी ते नर्तक्यौ ताः नर्तक्याः। ताः नर्तक्यः। अनन्तरं आस्था, सा अभिनेत्री, सा अभिनेत्री ते अभिनेत्र्यौ ताः अभिनेत्रयः ताः अभिनेत्र्यः। उत्तमम्। अंकिता, अभिनेत्रयः सा तपस्विनी, सा तपस्विनी, ते तपस्विन्यौ, ताः तपस्विन्यः। अनन्तरं सा देवी, सर्वाः वदन्तु सा ते देवी, देव्यौ ते ते देव्यौ, दिव्यौ ताः ताः देव्याः। देव्यः। उत्तमम्। इदानीं वयं नपुंसकलिङ्गे पठामः। तत् पुस्तकं, किं पुस्तकं पुस्तकं? तत् तत् पुस्तकं पुस्तकम्। पुस्तकम्। ते ते पुस्तके, पुस्तके ते पुस्तके, पुस्तके ते के, ते पुस्तके पुस्तके, तानि पुस्तकानि, तानि कानि, पुस्तकानि तानि तानि पुस्तकानि। पुस्तकानि तानि पुस्तकानि। तत् पुस्तकं, ते पुस्तके,
तानि पुस्तकानि। पुस्तकानि। अस्तु, तत्पुष्पं ते पुष्पे तानि पुष्पाणि। इदानीं सर्वाः वदन्तु, तत्फलं ते फले ते ता फले तानि तानि फलानि फलानि। तत्पर्णं तत्पर्णं ते पर्णे पर्णे तानि तानि पर्णानि। बहु सुन्दरम्। इदानीम् अञ्जलि वदतु, तद्वाहनं तत्वाहनं ते वाहनं में न ते वाहने। वाहने तानि वाहनानि। उत्तमम्। आस्था तद् यन्त्रं तत् यन्त्रं ते यन्त्रे तानि यन्त्राणि। अनन्तरं सृष्टि तच्चक्रं तत् चक्रं ते चक्रे तानि चक्राणि। उत्तमं। स्पष्टं वा? एकवारं पश्यतु। सः तौ ते पुंलिङ्गे, सः तौ ते प्रश्नः, कः कौ कः के। कौ के। स्त्रीलिङ्गे सा ते ताः, प्रश्नः का के का के ताः। काः। अनन्तरं नपुंसकलिङ्गः तत् ते तानि, प्रश्नः किं किं के केकानि। कानि। स्पष्टं वा? आम्। आम् महोदय। अग्रे पठामः वा? आम्। ततः पूर्वम् एकवारं परीक्षणं करोतु। अस्तु अस्तु। अंकिता भवती वदतु, सा पत्रिका। का पत्रिका। न अच्छा, एकवचने, द्विवचने, बहुवचने सा परिवर्तयतु। पत्रिका ते पत्रिके ताः पत्रिकाः। आस्था तत् यन्त्रम्। तत् यन्त्रं ते यन्त्रे तानि यन्त्राणि। बहु सुन्दरम्। अंजलि सा अध्यापिका। सा अध्यापिका ते अध्यापिके ताः अध्यापिकाः। उत्तमं। सृष्टि भवती वदतु, सा जननी। सा जननी ते जनन्यो ताः जनन्याः। बहु सुन्दरं। स्पष्टम्? अग्रे वयं पठामः। अहं पुनः स्क्रीन् शेर् करोमि। भवत्यः द्रष्टुं शक्नुवन्ति वा सूचयतु। दृश्यते? आम् महोदय। पश्यतु। आम् महोदय। एषः बालकः, एषः बालकः। समीपे एषः बालकः, सः बालकः, एषः बालकः। सः एषः बालकः। बालकः। समीपे एषः बालकः। एकवचने। द्विवचने एतौ बालकौ। बालकौ। बालकौ अनन्तरम् एते बालकाः। बालकाः। पश्यन्तु, सः तौ ते, एषः एषः एतौ एतौ एते। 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 समानता अस्ति। सः तौ ते, एषः एतौ एतौ एते। एते। केवलं पूर्वम् एकारस्य योजना अस्ति। सत्यं? आम् सः महोदय। एषः, तौ एतौ, ते एते। एते। स्पष्टं वा? आम्। अस्तु। तर्हि एषः बालकः, एतौ बालकौ, एते बालकाः। एते बालकाः। वयं किञ्चित् अभ्यासं कुर्मः। आस्था भवती वदतु। एषः वैद्यः एतौ वैद्यौ एते वैद्याः। उत्तमम्। अंकिता, सम्मतम्। एषः आरक्षकः एतौ आरक्षकौ एते आरक्षकाः। अंजलि, अर्चकः एषौ अर्चकौ एते अर्चकाः। पुनः वदतु। एषः अर्चकः एतौ अर्चकौ एते अर्चकाः। सुन्दरं। सृष्टि, एषः छात्रः एतौ छात्रौ एते छात्राः। बहु सुन्दरम्। अनन्तरं सर्वाः मिलित्वा वदन्तु। एषः एषः शिक्षकः शिक्षकः एतौ एतौ शिक्षकौ एते एते शिक्षकाः। शिक्षकाः। बहु सुन्दरं, सरलमस्ति। अनन्तरं वयं स्त्रीलिङ्गे पठामः। एषा एते पश्यतु, एताः एषा बालिका, एते बालिके, बालिके एताः बालिकाः। बालिकाः। अत्रैव अपि समाना परिस्थितिः अस्ति, समानः विषयः।
सा एषा ते एते ताः एताः। अस्तु, अभ्यासं कुर्मः। एषा शिक्षिका, एते शिक्षिके, एताः शिक्षिकाः। अनन्तरं वदतु अञ्जलि। एषा वैद्या, एते वैद्ये, एताः वैद्याः। उत्तमम्। आस्था। एषा आरक्षिका, एते आरक्षिके, एताः आरक्षिकाः। उत्तमम्। अनन्तरम् अंकिता। एषा तन्त्रज्ञा, एते तन्त्रज्ञे, एताः तन्त्रज्ञाः। अनन्तरं सृष्टि। एषा महिला, एते महिले, एताः महिलाः। बहु सुन्दरम्। अनन्तरं सर्वाः वदन्तु। एषा पाचिका, एते पाचिके, एताः पाचिकाः। बहु सुन्दरम्। अनन्तरं पश्यन्तु, एषा जननी, एते जनन्यौ, अन्यो एताः एताः जनन्यः। जनन्याः। अस्तु, एवं अञ्जलि वदतु। एषा नर्तकी, एते नर्तक्यौ, एताः नर्तक्याः। उत्तमम्। एताः नर्तक्यः। सृष्टि वदतु। एषा अभिनेत्री, एते अभिनेत्र्यो, एताः अभिनेत्र्यः। अनन्तरम् आस्था वदतु। एषा तपस्विनी, एते तपस्विनन्यौ, एताः तपस्विन्यौ। तपस्विनन्यः। तपस्वी चिह्नः तपस्वि नास्ति। तपस्विनी, तपस्विन्यौ, तपस्विन्यः। तपस्विन्यः। अस्तु, किञ्चित् अभ्यासं करोतु। अनन्तरम् अंकिता वदतु। एषा देवी, एते देव्यौ, एताः देव्याः। एताः देव्यः। स्पष्टं वा? अनन्तरं नपुंसकलिङ्गे आम्। वयं पठामः। एतत् पुस्तकम्, एते पुस्तके, एतानि पुस्तकानि। स्पष्टं वा? एतत् आम्। पुस्तकम्, एते पुस्तके, एतानि पुस्तकानि। एतत् पुष्पम्, एते पुष्पे, एतानि पुष्पाणि। तत् एतानि, एतत् एते एतानि। एतत् स्पष्टं वा? एते एतानि। एवं आस्था वदतु। एतत् फलम्। एतत् फलम्, एते फले, एतानि फलानि। सृष्टि। एतत् पर्णम्, एते पर्णे, एतानि पर्णानि। अनन्तरम् अंकिता। एतत् वाहनम्, एते वाहने, एतानि वाहनानि। अनन्तरम् अञ्जलि। एतत् चक्रम्, एते चक्रे, एतानि चक्राणि। बहु सुन्दरम्। अनन्तरम् एतद् यन्त्रं वदन्तु सर्वे, सर्वाः। एतत् यन्त्रम्, एते यन्त्रे, एतानि यन्त्राणि। एतानि यन्त्राणि। उत्तमम्। इदानीं वयम् एकवारं पश्यामः। एषः, एतौ, एते, कः कौ के। पुंलिङ्गे। स्त्रीलिङ्गे एषा, एते, एताः, का के काः। नपुंसकलिङ्गे एतत्, एते, एतानि, किं, के, कानि। स्पष्टं वा? एवम् एकवारं पश्यन्तु। प्रथमे किमस्ति? दूरे। पुंलिङ्गे दूरे, एकवचने सः, द्विवचने तौ, बहुवचने ते। समीपे एषः, एतौ, एते। प्रश्नः, कः कौ के। इदानीं स्त्रीलिङ्गे वयं दूरे, सा ते ताः। समीपे एषा, एते, एताः। प्रश्नः, का के काः। अनन्तरं नपुंसकलिङ्गे तत् ते तानि दूरे। समीपे एतत्, एते, एतानि। अनन्तरं प्रश्नः, किं के कानि। एतानि रूपाणि वयं स्मरामः। स्मरामः, प्रयोगम् अपि कुर्मः। अस्तु, विषयः स्पष्टः वा?
इदानीं वयं किञ्चित् पुस्तकं पश्यामः। पुस्तकदर्शनात् पूर्वं वयम् एकं कार्यं कुर्मः। अहं उत्तरं वदामि, भवत्यः सर्वे प्रश्ननिर्माणं कुर्वन्तु। अस्तु? यथा सः बालकः, प्रश्नः कः बालकः कः बालकः, अनन्तरं तौ बालकौ, कौ कौ बालिकौ बालकौ कौ बालकौ, अनन्तरं वदतु ते बालकाः, के बालकाः के बालकाः के बालकाः, अनन्तरं वदतु सा बालिका, का का बालिका बालिका का बालिका, अथवा इतोपि प्रश्नः भवति, का बालिका वा सा इस- बालिका ना, इसके सा अलावा का भी, हाँ, सा सा का का, का बालिका सा, का अस्तु, बालिका का, एवमेव प्रश्नाः अपि भवन्ति। सम्यक्, अस्तु। अनन्तरं ते बालिके, प्रश्नः, के के बालिके बालिके अथवा बालिके बालिके के अथवा ते के के ते के अथवा के ते उत्तमं, सम्यक्, उत्तमम्। अनन्तरं ताः बालिकाः, प्रश्नः, काः काः बालिकाः अथवा बालिकाः बालिकाः ताः बालिकाः कः, अनन्तरं अथवा ताः काः ताः कः, उत्तमम्। काः अनन्तरं ताः ताः ताः, अस्तु, भवत्यः अवगतवत्यः, उत्तमं, सम्यक्। एवमेव भवत्यः पुस्तकानि पश्यन्तु। अस्माकं तृतीयपाठः सम्पन्नः। इदानीं पुस्तक आधारेण वयं पश्यामः। पुस्तके किम् अस्ति? सर्वेषां समीपे पुस्तकानि सन्ति वा? आं महोदय महोदय अस्तु, तर्हि पुस्तकम् उद्घाटयन्तु। पृष्ठसङ्ख्या प्रायशः 39 39 इति अस्ति प्रायशः। सर्वाः लिखितवत्यः वा? आं महोदय अस्तु, वचनम् एकवारं पुस्तकानि पश्यन्तु। अहम् अपि पश्यन्ति वा? एकवारं पश्यन्तु। आं महोदय दृश्यते वा? पश्यतु। आं महोदय किमस्ति वदतु? कः कौ के किमस्ति? गजः गजौ गजाः गजः गजौ गजाः, अनन्तरम् अश्वः अश्वः, अश्वौ अश्वौ अश्वाः छात्रः छात्रौ छात्राः इदानीं वदतु अध्यापकः अध्यापकौ अध्यापकाः अध्यापकाः अध्यापकौ अध्यापकाः। सम्यक्। अनन्तरं मयूरः मयूरौ मयूराः अनन्तरं वृक्षः वृक्षौ वृक्षौ वृक्षाः वृक्षाः वानरः वानरौ वानरौ वानरः सूर्पः अनन्तरं सूर्पौ सर्पौ सूर्पाः बकः बकौ बकाः बकाः भल्लूकः भल्लुकौ भल्लुकाः भल्लुकाः बहु सुन्दरम्। अनन्तरम् अत्र एकवचने अस्ति, द्विवचने अस्ति। द्विवचन इदानीं का वदति? सृष्टि वदतु। अश्वः अश्वौ एकः भल्लुकः भल्लुकौ वदतु। अस्तु, आस्था वदतु। भल्लुकः भल्लुकौ मयूरः मयूरौ शुकः अनन्तरं शुकौ अनन्तरं वानरः वानरौ मूषकः मूषकौ अनन्तरं कपोतः कपोतौ मीनः मीनौ सम्यक्।
इदानीं बहुवचने, एकवचने बहुवचने का वदति? सृष्टि वदतु। मृगः मृगाः बिडालः बिडालाः बकः बकाः पत्रवाहकः पत्रवाहकाः सौचिकः सौचिकाः व्याधः व्याधाः घटः घटाः कच्छपः कच्छपाः सर्पः सर्पाः कपोतः कपोताः। बहु सुन्दरम्। अनन्तरं पश्यन्तु, एषः कः? एषः एषः बालकः। बालकः। एतौ कौ? एतौ बालकौ। एते के? एते एते बालकाः बालकाः। बालकाः। अनन्तरम् अस्ति, एषः कः? एषः एषः सिंहः। सिंहः एतौ एतौ कौ? एतौ एतौ सिंहो सिंहौ एते के? एते एते सिंहाः। सिंहाः हा। एवम् अत्र अस्ति, अत्र रिक्तस्थानानि भवत्यः सर्वे पूरयन्तु। अभ्यासः 21 एवं सर्वं पूरयन्तु। अस्तु। अनन्तरं स्त्रीलिङ्गे पश्यतु, अजा अजे अजाः। अनन्तरम् अञ्जलि भवती वदतु। लता लते लताः हम्म, माला माले मालाः कलिका कलिके कलिकाः मक्षिका मक्षिके मक्षिकाः पीपीलिका पीपीलिके पीपीलिकाः छात्रा छात्रे छात्राः अध्यापिका अध्यापिके अध्यापिकाः पेटिका पेटिके पेटिकाः पत्रिका पत्रिके पत्रिकाः हा, सुन्दरम्। अनन्तरं पश्यतु, नर्तकी नर्तक्यौ नर्तक्यः। नर्तक्यः। अङ्किता भवती वदतु। नारी नार्यो नार्यः घटी घट्यो घट्यः भिक्षुकी भिक्षुक्यो भिक्षुक्यः कर्तरी कर्तर्यो कर्तर्यः चालनी चालन्यो चालन्यः लेखनी लेखन्यो लेखन्यः अङ्कनी अङ्कन्यो अङ्कन्यः नदी नद्यो नद्यः उत्तमं, पर्याप्तम्। अनन्तरं सृष्टि भवती वदतु, एकवचने द्विवचने, यथा लेख लेखनी लेखन्यौ। लेखनी लेखन्यो सूची सूच्यो अंकनी अंकन्यो छुरिका छुरिके भिक्षिका भिक्षिके पेटिका किमस्ति? भिक्षिका मधुमक्षिका। न, मक्षिका मक्षिका। सॉरी भिक्षिका। क्षम्यतां महोदय मक्षिका मक्षिके पेटिका पेटिके अजा अजे माला माले छात्रा छात्रे कलिका कलिके। बहु सुन्दरम्। अनन्तरम् आस्था वदतु, एकवचने बहुवचने अस्ति। स्थालिका स्थालिकाः द्विचक्रिका द्विचक्रिके अ, गृहगोधिका बहुवचने द्विचक्रिका द्विचक्रिकाः। द्विचक्रिका द्विचक्रिका द्विचक्रिकाः गृहगोधिका गृहगोधिकाः गायिका गायिकाः सूची सूच्यः वेल्लनी वेलन्यो वेलन्यः वेलन्यः नर्तकी नर्तक्यः अनन्तरं तूला अस्ति, तूला तूलाः। अस्तु। अस्तु महोदय। अनन्तरं पश्यतु, एषा का? एषा एषा वृत्ति। वृद्धा। एते के? एते एते वृद्धे वृद्धे। एताः काः? एताः एताः वृद्धाः वृद्धाः। एषा का? एषा अजा अजा एते के? एते एते अजे अजे एताः एताः काः? अजाः एताः अजाः अजाः। एवं भवत्यः सर्वाः लिखन्तु। कारणं बहु अभ्यासाः सन्ति, भवत्यः स्वयं पठन्तु। अस्तु, वयम् अग्रे किञ्चित् पठामः। अग्रे पश्यन्तु, विमानं विमाने विमानानि अस्ति। व्याजनं व्याजने व्याजनानि। व्यजनानि सृष्टि भवती पठतु। छत्रं छत्रे छत्राणि सिंहासनं सिंहासने सिंहासनानि पात्रं पात्रे पात्राणि नानकं नानके नानकानि गृहं गृहे गृहाणि नेत्रं नेत्रे नेत्राणि कमलं कमले कमलानि वस्त्रं वस्त्रे वस्त्राणि। बहु सुन्दरम्।
अनन्तरम् अभ्यासः षट्विंशतिः एकवचने बहुवचने अस्ति किं कानि अंजलि वदति वा विमानं विमानानि विमानं विमानानि छत्रं छत्राणि फलं फलानि वस्त्रं वस्त्राणि पुष्पं पुष्पाणि पत्रं पत्राणि अत्र किमस्ति पुष्पं पुष्पाणि व्याजनं व्याजनं व्याजना व्याजनानि व्यजनं व्यजनानि अनन्तरं नेत्रं नेत्राणि वस्त्रं वस्त्राणि अष्टस्थाने वस्त्रं नाम किं वस्त्रं न उतकं युतकं युतकं युतकानि युतकं अनन्तरं युतकानि उरुकं पेण्ट् उरुकम् उरुकानि युतकम् उरुकम् अस्तु अनन्तरं नव पत्रं पत्राणि हम्म, फलं फलानि किं फलं फलस्य नाम किं का जानाति पनसं पनसं पनसानि पनसानि पनसं जानाति वा पनसं किम् अस्ति आम् महोदय कटहल कटहल अस्ति कठाल् अस्ति सत्यम् उत्तमं कठल् भवत्याः काः काः पनसं खादन्ति पनसं प्रियमस्ति आम् महोदय आं कस्य महोदय बहु प्रियमस्ति ओ सम्यक् पक्यपनसं वा पक्यपनसं प्रियमस्ति न न महोदय महोदय सब्जी अस्ति ओ फलं न हरितं हरितं पनसम् आम् अस्तु अनन्तरं पश्यन्तु एकवचने द्विवचने अस्ति किमस्ति न आलुकम् आलुकम् आलुके आलुके अनन्तरं लशुनं लशुनं लसुने लशुने अनन्तरं क्रीडकं क्रीडके न अत्र क्रीडनकं क्रीडनकं क्रीडकं क्रीडकं क्रीडनके क्रीडके अनन्तरं व्यजनं व्याजनं व्यजने व्याजने हम्म, अनन्तरं पत्रं पत्रे पत्रं पुस्तकं पत्रे पुस्तके पुस्तकं पुस्तके वाहनं लोकयानं वाहने लोकयाने विमानं विमाने छत्रं छत्रे छत्रं छत्रे उपनेत्रम् उपनेत्रम् नेत्रम् उपनेत्रे उपनेत्रे सुन्दरम् अनन्तरम् एतत् किम् एतत् पुस्तकम् एते के एते एते पुस्तके पुस्तके एतानि कानि एतानि पुस्तकानि एतत् किम् एतत् एतत् पुष्पम् पुष्पम् एते के एते एते पुष्पे पुष्पे एतानि कानि एतानि एतानि पुष्पाणि पुष्पाणि एतत् किम् एतत् एतत् फलम् फलम् एते के एते एते फले फले एतानि कानि एतानि फलानि एवं भवत्यः सर्वे लिखन्तु अस्तु अग्रे अस्तु चलामः पश्यन्तु पुंलिङ्गे एषः एतौ एते स्त्रीलिङ्गे एषा एते एताः नपुंसकलिङ्गे एतत् एते तत् एते एतानि एता एषः बालकः एतौ बालकौ बालकौ एते एते बालकाः एताः बालकाः एषा बालिका एषा बालिका एते बालिके बालिके एताः ताः बालिकाः बालिकाः नपुंसकलिङ्गे एतत् पुस्तकम् एतत् पुस्तकम् एते एते पुस्तके पुस्तके एतानि पुस्तकानि एतानि पुस्तकानि स्पष्टं वा अनन्तरं वयं सः तौ ते दूरे एकवचने द्विवचने बहुवचने पुंलिङ्गे सः तौ ते यथा सः कः सः सः काकः काकः तौ कौ तौ काकौ ते के ते काकाः सः कः सः कपोतः तौ कौ तौ कपोतुः कपतौ कपोतौ कपोतौ ते के ते कपोताः सः कः सः मकरः तौ कौ तौ मकरौ ते के ते मकराः सः कः सः सैनिकौ सः तौ कौ सैनिकः
हाँ, तौ स- सैनिकौ ते ते सैनिकाः। हाँ, सुंदर। एवं भवत्यः सर्वाः अभ्यासं कुर्वन्तु, लिखन्तु, पठन्तु, अग्रे गच्छामः। सा का स्त्रीलिंगे, सा चटका। ते के ते चटके ताः काः। ताः चटकाः। सा का शाखा। सा सा शाखी ते के ते शाखे ताः काः। ताः शाखाः। ताः शाखाः। स्पष्टं वा? आम् एवं सा ते ताः एवम् अस्ति। भवत्यः लिखन्तु, अहम् अत्र अधिकं न पाठयामि। पुस्तक आधारेण भवत्यः लिखन्तु। अनन्तरं नपुंसकलिङ्गे अपि अस्ति, तत्फलं ते फले तानि फलानि, तत्पुष्पं ते पुष्पे तानि पुष्पाणि, तानि पुष्पाणि। तद्गृहं ते गृहे तानि गृहाणि, तद्व्यजनं ते व्यजने तानि व्यजनानि, एवं तत्पर्णं ते पर्णे ते तानि पर्णे पर्णानि। तानि पर्णानि। एवं भवत्यः लिखन्तु। अत्र अवधेयं प्रथमा विभक्तिः। एतत् शब्दः पुंलिङ्गे एषः एतौ एते, स्त्रीलिङ्गे एषा एते एताः, नपुंसकलिङ्गे एतत् एते एतानि। तत् शब्दः सः तौ ते पुंलिङ्गे, स्त्रीलिङ्गे सा ते ताः, नपुंसकलिङ्गे तत् ते तानि। अनन्तरं प्रश्नः, पुंलिङ्गे कः कौ के, स्त्रीलिङ्गे का के काः, नपुंसकलिङ्गे किं के कानि। एवं प्रथमविभक्तौ संज्ञाशब्दाः अस्ति। बालकशब्दः बालकः, बालकौ, बालकाः, बालिका, बालिके, बालिकाः, नदी, नद्यौ, नद्यः। अनन्तरं किमस्ति? पुस्तकं, पुस्तके, पुस्तकानि। एवं भवत्यः सर्वे लिखन्तु। अस्तु। पृष्ठसङ्ख्या 69 पर्यन्तं भवत्यः सर्वे एव लिखन्तु। अस्तु। अस्तु महोदय। कोऽपि प्रश्नः अस्ति चेत् भवत्यः प्रष्टुं शक्नुवन्ति। तर्हि 69 नवषष्टिः पृष्ठसङ्ख्यापर्यन्तं भवतीनाम् अभ्यासः अस्ति, गृहकार्यम् अस्ति। भवतीनां कोऽपि प्रश्नः अस्ति वा? कोऽपि प्रश्नः अस्ति चेत् पृच्छतु।